ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। पश्यन्तु अयि भो प्रिय मित्राणि महाप्रभु बलभद्रः कथं दोलायमान भूत्वा अधुना भूमिं प्रति आगच्छति। पश्यन्तु नृत्यकाराः कथं नृत्यं परिवेषणं कुर्वन्ति। वाद्यकाराः वाद्यं वादयन्ति। एवं रूपेण महाप्रभु स्वगृहे प्रविशन्ति। आहा, एतत् दृश्यं मनोहरम् आनन्ददायकं च वर्तते। दर्शनेन एव आनन्दः सन्तोषः अनुभवति।